వేదాంతదేశిక యతీంద్ర కటాక్షలబ్ధత్రయ్యంతసారమణపద్యగుణం బుధాగ్ర్యం నారాయణాద్య యతిధుర్యకృపాభిషిక్తం శ్రీరంగనాథ యతిశేఖరం ఆశ్రయామః. తనూజి విష్ణువర్ధనాచార్య. தனூஜ விஷ்ணுவர்தன் இங்கே திருப்பதி வேதிக் யூனிவர்சிட்டியில் నెల్లూరు జిల్లా వాకాడు దగ్గర తూర్పిల్ అని చిన్న పల్లెటూరు. తూర్పిల్ అని நம்ம கேஇ தேவநாதாச்சார்ட்ட ரிசர்ச் பண்ணார். தேவநாதாச்சார்ட்ட என்ன விஷயம் சொல்கிறோம்? వైఖానస సిద్ధాంత வைகான சித்தாந்தத்தை பற்றி அந்த வீடியோ எடுக்கிறேன். சோதி மாற்றிக்கிறாங்க. எப்படி வேணாம் தெலுங்குலேயே சர்ச் பண்ணி, தெலுங்குன்னா தெலுங்கு, இல்லை తమిళనా తెలుగు, ఏమీ భాషలు ఏదో ఏమీ ఇక్కడ ఏమీ ప్రాబ్లం లేదు. అర్థం నిరుపమ గుణసింధుర్నిత్యలక్ష్మీ సమేతః నిఖిల నిగమవేద్యో నిస్తులో వెంకటేశః నిజచరణ సమర్చాసక్త భక్తౌఘరక్షీ నివసతు హృదయేమి స్వాంగ్రిభక్తిం వితన్వన్. నమస్సభాయే. అత్ర సభాయాం విరాజమానేభ్యः ఆచార్యేభ్యः నమస్కారాన్ వితీర్య వైఖానస సిద్ధాంత విషయే యథామతి యదా గురు కృపాబలం కించిదివ వక్తుమిచ్చామి. వైఖానస సిద్ధాంతః ఇతి సిద్ధాంత విషయే यत्र कुत्रापि एकः प्रत्येकग्रन्थः नास्त्येव. किमर्थमित्युक्ते भगवतः श्रीमहाविष्णोः मानसपुत्रेण विखनसा भगवच्छास्त्रं भृगुमरीचि अत्रि कश्यपेभ्यः उपदिष्टं. विशिष्य तेनैव महर्षिणा सूत्रम् एकं विनिर्मितं लोकानुग्रहाय. तस्मिन्नेव सूत्रे 18 संस्काराः उक्ताः. अथ निषेकादिसंस्कारान् व्याख्यास्यामः इत्यारभ्य ऋतुसंगमन गर्भादान पुंसवन सीमंत विष्णुबलि जातकर्म उत्थान नामकरण अन्नप्रासन प्रवासागमन पिंडवर्धन चौल उपनयन पारायण व्रतबंध विसर्ग उपाकर्म समावर्तन पाणिग्रहणानीति 18 संस्काराः इति तत्र उक्ताः. एवं तेषां संस्काराणाम् उपदेशानन्तरं तस्मिन्नेव सूत्रे भगवद् आराधनमपि तत्र किञ्चिदिव खण्डद्वये तैः सम्यक् उपदिष्टं विखनो मुनिना. तत्र ते वदन्ति, नित्यं गृहे देवायतनेव भक्त्या भगवन्तं नारायणमर्चयेत् तद्विष्णोः परमं पदं गच्छतीति विज्ञायते इति तत्र सूत्रं वर्तते. तत्र गुरूणां विखनो मुनीनाम् अभिप्रायः एवं वर्तते, नित्यं गृहे देवायतनेव भक्त्या भगवन्तं नारायणम् अर्चयेत्. गृहे वा भवतु देवायतने वा भवतु नित्यं भगवदाराधनं करणीयं. तच्च भगवदाराधनमेव परममोक्षोपायः भवति इति विखनो महर्षेः अभिप्रायः उपदेशः वर्तते. किन्तु तच्च भगवदाराधनं कथं वा
मोक्षाय परमोपायः भवति इति तत्र प्रश्नः उदेति। तत्र ते वदन्ति प्रतिनित्यं ब्रह्मचर्य गृहस्थाश्रम वानप्रस्थ सन्यासाश्रमिणः ये वर्तन्ते तेषां सर्वेषामपि धर्मः वर्तते, स्वस्वकीयधर्मः। अवश्यं तादृशधर्मपालनं करणीयं। तादृशधर्मपालने यत्र कुत्रापि किञ्चिदिव दोषः यदि स्यात् तादृशदोषपरिपूर्तिः अनेन भगवदाराधनेन भवति। भगवदाराधनस्य प्रथमं फलम् एतद् भवति, द्वितीयं फलमपि भवति भगवदाराधनस्य, तच्च फलं मोक्षः इति। तत् कथम् इत्युक्ते तत्र ते वदन्ति उद्गीतोपासनवत् इति वदन्ति। तन्निर्धारणस्य पृथग्यः प्रतिबन्धः फलम् इति सूत्रं वर्तते वेदान्ते। तत्र उद्गीतोपासनस्य विधिः एवं वदन्ति, तन्निर्धारणस्य अनियमः पुनग्यः प्रतिबन्धः फलम् इति। तत्र उद्गीतोपासनं यज्ञाचरणसमये अवश्यं करणीयम् इति नियमः यत्र कुत्रापि नास्ति श्रौतसूत्रेषु, किन्तु यज्ञाचरणसमये अवश्यम् उद्गीतोपासनं कुर्वन्ति सर्वत्र। किन्तु यत्र कुत्रापि उद्गीतोपासनं करणीयमिति नोक्तं किल, तर्हि किमर्थं कुर्वन्ति इति सन्देहः उदेति। तत्र समाधानम् एवं वर्तते, उद्गीतोपासनस्य फलं वर्तते पृथक् हि अप्रतिबन्धरूपं फलम्। यज्ञफलप्राप्तौ क्लेशाः यदि सम्भवन्ति तादृशक्लेशानां परिहरणम् अनेन उद्गीतोपासनेन भवति इति तत्र समाधानं वर्तते। एवमेव उद्गीतोपासनस्य मोक्षमपि फलं वर्तते इति अन्यत्र ब्रह्मविद्यासु सर्वासु उक्तमस्ति। 32 सन्ति विद्याः तव पदभजने इति वदन्ति। तत्र सर्वत्र ब्रह्मविद्यासु उद्गीतोपासनस्य वैभवं वर्तते एव। एवमेव यथा उद्गीतोपासनं वर्तते, अंगतया पठितं वा ब्रह्मविद्या उपासनस्य उद्गीत उपासनस्तावत् अंगतया पठितं वा अवश्यकरणीयमिति नियमः अस्ति वा? अवश्यकरणीयमिति नियमः नास्ति। तस्मात् तद् अंगतया न पठितम्। अनुष्ठाने एवं कुर्वन्ति। अनुष्ठाने सर्वे उपासकाः स्वकीयविघ्ननिवृत्त्यर्थम् अनुष्ठाने एवं कुर्वन्ति। स्वकीयविघ्ननिवृत्त्यर्थम् एवं मोक्षफलप्राप्त्यर्थं च। उद्गीतोपासनम् अकरणेन दोषः सम्भवति वा न वा? उद्गीतोपासनं विना आम् आम् यद्यपि अंगतया न प्रतिपादितं चेत् तत् करणे यदि न कुर्मश्चेत् अंगतया न प्रतिपादितमस्ति उद्गीतोपासनं यदि अंगतया न प्रतिपादितमिति कृत्वा तर्हि मोक्षं प्राप्तुं शक्नुमः वा तद् अकृत्वा? उद्गीतोपासनं कृत्वा मोक्षप्राप्तिः लभ्यते वा? यद्येवम् अवश्यं करणीयं चेत् तर्हि तत्र नियमः अस्ति, परन्तु आकरणे प्रत्यवायः तस्मिन्नेव समये। यद्येवं नियमो नास्ति चेत् तर्हि तत्र यज्ञाचरणसमये उद्गीतोपासनम् अवश्यं करणीयमिति नियमः नास्ति। तस्मादेव कारणात् अकरणे प्रत्यवायः इत्यपि वक्तुं नैव शक्यते। नास्ति एवं। किन्तु उद्गीतोपासनवत् भवति भगवत् आराधनमपि इति तत्र महर्षिणाम् अभिप्रायः। तत्र उद्गीतोपासनवत् इति वदन्ति किल, तत्र वत् इति उक्तं किल, तत्रापि किञ्चित् स्वारस्यं वर्तते। उद्गीतोपासनवत् अस्ति, किन्तु यथा उद्गीतोपासनं तत्र अङ्गतया न प्रतिपादितं तद्वत् अत्रापि इति वक्तुं नैव शक्यते। अत्र तावत् अवश्यं करणीयमिति नियमः वर्तते। सूत्रे अवश्यं करणीयम्। उदाहरणमपि असमीचीनः किञ्चिदिव किञ्चित् एवं किञ्चित् अवगमनार्थमेव एवम् उक्तं,
तदर्थमेव वत् इति उक्तं, किन्तु अत्र तावत् अवश्यं भगवद्विग्रहाराधनं करणीयमिति नियमः। नित्यं गृहे देवायतने वा भक्त्या भगवन्तं नारायणमर्चयेत् तद्विष्णोः परमं पदं गच्छति इति विज्ञायते इति विधिसूत्रमपि वर्तते। तस्मात् अवश्यं भगवद्दिव्यमङ्गलविग्रहाराधनं करणीयम्। स्वरूपसाजात्यं वर्तते, स्वभावसाजात्यं सत्यं सत्यं एवमेव वक्तव्यम्। एवं च भगवद्दिव्यमङ्गलविग्रहाराधनमेव श्रेयान् मुक्त्युपायः इति तत्र विखनोमुनिना प्रतिपादितं। तत्र वैखानसकल्पसूत्रे तावत् एवं वदन्ति महर्षयः, सगुणे ब्रह्मणि बुद्धिं निवेश्य पश्चात् निर्गुणमाश्रित्य नित्यं मोक्षे यत्नं कुर्यात् इत्यपि अन्ते वदन्ति। अत्रापि महर्षिणाम् अभिप्रायः एवं वर्तते, सगुणे ब्रह्मणि इत्युक्ते तत्र साकारे दिव्यमङ्गलविग्रहे परब्रह्मणि बुद्धिं निवेश्य पश्चात् निर्गुणमाश्रित्य इत्यत्र निर्गुणं नाम निरञ्जनं निर्विकल्पं वेदान्तवेद्यं सर्वव्यापिनं परमात्मानं मनसि निधाय सगुणे ब्रह्मणि बुद्धिर्निवेश्य पश्चात् निर्गुणमाश्रित्य नित्यं मोक्षे यत्नं कुर्यात्। एवमेव नित्यं भगवत्कैङ्कर्यं करणीयम् इति तेषाम् अभिप्रायः। उपदेशः अभिप्रायः इत्यपि न वक्तव्यम्, उपदेशः वर्तते। अत्र तावत् इतोपि कथं वक्तव्यम् इत्युक्ते तत्र ते वदन्ति, लक्ष्मीविशिष्टाद्वैतभाष्यम् इति अत्र तिरुमलक्षेत्रस्थ अर्चकाः श्री श्रीनिवास दीक्षितेन्द्राः लक्ष्मीविशिष्टाद्वैतभाष्यमिति एकं ग्रन्थम् अनुगृहीतवन्तः। तत्र वदन्ति, लक्ष्मीशः विश्वसृष्टिस्थितिलयजनकः ब्रह्मवेदान्तवेद्यः भोग्यो नित्यैश्च मुक्तैः निरतिशयसुखस्वप्रकाशोऽखिलेशः ब्रह्मैर्ब्राह्मैरवाप्यः जपहुतसगुणाराधनध्यानमार्गैः भक्तैः वेदान्तनिष्ठैः श्रितदुरितहरः पातु न श्रीनिवासः इति अस्य सिद्धान्तस्य सारम् एकस्मिन्नेव श्लोके ते उक्तवन्तः। प्रथमं कस्य आराधनं करणीयं, यस्य कस्यापि एवं रूपेण दिव्यमङ्गलविग्रहाराधनं कर्तुं शक्यते वा, नित्यं गृहे देवायतने वा भक्त्या भगवन्तं नारायणमर्चयेत् इत्युक्तं, कः नारायणः भवितुमर्हति इत्युक्ते लक्ष्मीविशिष्ट एव नारायणः, नान्यः। तत्र वदन्ति, लक्ष्मीविशिष्ट एवैकः प्रपत्तव्य इहोदितः, नान्यः। लक्ष्मीविशिष्टस्य एव प्रपत्तिः कार्या, तस्यैव भगवत्कैङ्कर्यमपि करणीयं, तस्यैव दिव्यमङ्गलविग्रहाराधनं करणीयं, न अन्यस्य इति तेषाम् अभिप्रायः वर्तते। लक्ष्मीविशिष्ट एव लक्ष्मीशः विश्वसृष्टिस्थितिलयजनकः, स एव विश्वस्य सृष्टिस्थितिलयजनकः अपि भवति, स एव लक्ष्मीविशिष्टः अपि भवति। तस्य भगवद्दिव्यमङ्गलविग्रहाराधनमेव करणीयं, नान्यस्य भगवद्दिव्यमङ्गलविग्रहस्य इति तत्र वदन्ति। अत्रापि अस्माकं सम्प्रदाये तत्र गुरवः बहवः सन्ति। अस्माकं सम्प्रदायेपि भगवद्विग्रहं वर्तते चेत् तस्मिन् विग्रहे हृदये त्रिकोणाकारमण्डलम् अस्ति चेदेव तस्य विग्रहस्य आराधना। यदि तत्र हृदयस्थाने त्रिकोणाकारमण्डलं न भवति, तस्य विग्रहस्य आराधनम् अस्माभिः नैव क्रियते। किमर्थमित्युक्ते तत्र त्रिकोणाकारमण्डलमेव लक्ष्मीविशिष्टत्वसूचकं, श्रीवत्सचिह्नम् इति अस्माकं गुरुपरम्परा, एवमेव आचार्यपरम्परा, सिद्धान्तपरम्परा विद्यते। तस्मात् कारणात् लक्ष्मीविशिष्टस्यैव भगवद्दिव्यमङ्गलविग्रहाराधनं करणीयं, तस्य आराधनमेव श्रेयान् मुक्त्युपायः सर्वेषां भवति इति अस्माकं वैखानससिद्धान्ते एवं वदन्ति। अत्रापि वदन्ति, अनुष्णोपलमादित्यात् उष्णत्वं प्राप्य तद्यथा परमात्मदर्शनात् आत्मबन्धो नित्यस्वभावतः। तत्र सर्वे भगवद्दर्शनार्थं बहवः गच्छन्ति, भगवत्कैङ्कर्यार्थं गच्छन्ति। तत्र कथं वा फलम् आगच्छति इत्युक्ते अत्र वदन्ति, उष्णत्वगुणरहितोपि उपलस्य
लघु स्टोन् अस्ति तस्य स्वाभाविकतया किमपि गुणं नास्ति उष्णत्वं वा शीतलत्वं वा किमपि नास्ति किन्तु अनुष्णोपलम् आदित्यात् यथा उष्णत्वं प्राप्यते यदि आदित्य पुरतः यदि तम् उपलं यदि स्थापयामः तदा किञ्चित् उष्णत्वं तस्य भवति लभ्यते तद्वदेव सदा सर्वदा प्रतिनित्यम् अयमात्मा भगवद्दिव्यमङ्गलविग्रह दर्शनेन किञ्चिदिव मायां त्यक्त्वा स्वस्वरूपज्ञानं प्राप्य तत्र मोक्षाय अर्हः सः भवति अतः सदा सर्वदा भगवद्दिव्यमङ्गलविग्रहाराधनम् अवश्यं करणीयम् इति अत्र सिद्धान्तः वर्तते एवमेव मया एव किञ्चित् मम विद्यावारिधि अन्ते एवं रूपेण किञ्चित् आरचितं वर्तते विग्रहाराधनस्य वैशिष्ट्यं तदुक्त्वा अहं विरमामि नास्ति लोकोत्तरो धर्मः विग्रहाराधनात् परः नास्ति सर्वोत्तमा सेवा सेवाया हरिमन्दिरे नास्ति सर्वाग्रियं स्थानं कैङ्कर्याच्च हरे ध्रुवं नास्ति दिव्याद्भुतं भाग्यं विष्णोर्बेरार्चनात् परं नास्ति तस्मात् परं ज्ञेयं सकलं निष्कळञ्च यत् फलं ज्ञानं सकलनिष्कळज्ञानमेव ज्ञानम् अन्यत् ज्ञानं ज्ञानमेव न भवति नास्ति नास्त्येव नास्त्येव मोक्षो मे मापतेः पदात् मापतेः पदात् मोक्षः मम नास्त्येव अस्माकं सिद्धान्ते मोक्षः इत्युक्ते वैकुण्ठगमनं तावत्पर्यन्तं गमनीयमिति न नास्ति भगवद्दिव्यमङ्गलविग्रहाराधनपुरतः अहम् इदानीम् अर्चनं करोमि इति सङ्कल्प्य यदि तत्र स्थानम् अस्माकं प्राप्यते तदा एव अहं मुक्तः मम मोक्षस्थानम् अत्रैव अस्ति इति अस्माकम् अभिप्रायः वर्तते इति उक्त्वा इति दोषाः सन्ति चेत् मां क्षम्यताम् इति सम्प्रार्थ्य अहं विरमामि धन्यवादः महान् सन्तोषः तनूज विष्णुवर्धनाचार्यः सम्यक् प्रतिपादितवन्तः वैगानसिद्धान्तमधिकृत्य